अथ श्रीमुख्यप्राणाष्टकम्। भक्तिं श्रीरमणस्य पादयुगले प्रीत्या प्रदेहीशमच्चित्तं तत्पदपद्मचिन्तनरतं नित्यं विधेह्यच्युतं त्वत्तातं मयि सुप्रसन्नमधुना विज्ञाप्य कुर्वञ्जसा स्वामिन् प्राणगणाधिनाथ दयया दासं हि मां पालय। त्वय्युत्तिष्ठति यत्कले वरमभूत् पातैकपात्रं सुरास्त्रातुन्नैव हि शेकुरादिपुरुषो प्यासीदुपेक्षारतः श्वासाख्यं मनुमस्य यत्तव वशं ब्रूते विगीता श्रुतिः सत्वं प्राणगणाधिनाथ दयया दासं हि मां पालय। येनात्मीयजनावनाय बलिना नीतः पुरोच्चाचलस्तीर्णः पूर्णपयोनिधिः खलहृता दृष्टा च सीताकृतिः तत्ते किं कथनीयमस्ति जगति व्यक्तस्य सत्पालने स्वामिन् रामपदाब्जभृङ्गतदव श्रीमन्हनुमन्नमः। सेवाभिः परितुष्टधीः कविजनैर्गेयाभिराद्यः पुमान् ब्रह्माणं किल भाविनं समतनोत्सन्तं भवन्तं प्रभुः साम्राज्ये सति विस्मृतिर्निजजने निन्द्या हि यत्त्वादृशां स्वामिन् रामपदाब्जभृङ्गतदव श्रीमन्हनुमन्नमः। कामीयेन हि कीचको विनिहतः क्रोधी च दुःशासनः स्तब्धो लुब्धसुयोधनश्च मणिमान् मुग्धो मदान्धो बकः कृष्णेर्ष्याभिरतश्च मागधपतिः षड्वैरिवर्गात् सदा सत्वं भीमगुणाभिरामदयया दासं हि मामुद्धर। दाहाद्येन विमोचितो निजजनः सत्वं भवाग्नेरव स्वीयाध्वप्रतिबन्धकश्च निहतः किर्मीरनामारणे प्रोद्यन्मध्वमताध्वगस्य सदय प्रत्यर्थनः सादय स्वामिन् सोमकुलाग्रगण्य भवतः पोतं हि मां न त्यज। विद्वत्सिन्धुमहोदय द्विजपथ प्रज्ञप्तिबीजोदय प्रत्यर्थ्यम्बुजमुद्रण प्रियजन प्रत्यूह घर्मादन हृल्लग्नामलकृष्णसस्मितदया वीक्षा सुधाधिष्ण्यमां श्रीमन्मध्वमुनीन्द्रचन्द्रकुमुदस्थानीयमुद्बोधय। यद्वागाख्यकराः सतां सुखकरा दुर्वादिगर्वज्वराः सद्विद्याम्बुधिपोषको यदुदयो विद्याम्बुधेशोषकः यः शर्वेण शिरोद्धृतोऽपि विशदं चक्रे मुरारेः पदं सोऽव्यादद्भुतमध्वतारकपतिर्हार्दान्धकारच्युतिः पद्यानामिदमष्टकं प्रविलसन्मध्वाकृतिस्पष्टकं तद्दासप्रियवादिराजयतिना तद्दत्तवाग्भूतिना हृद्यं यः पठतीरितं सुचरितं सस्याद्दिशामष्टके माद्यन्मायि मतङ्गभङ्गकरणे सिंहप्रबर्हप्रभः। इति श्रीभासमीरवादिराजतीर्थ श्रीचरणविरचितं श्रीमुख्यप्राणाष्टकम्।